नमो भगवते वासुदेवाय। अथ नवमोऽध्यायः। श्रीशुक उवाच। अंशुमांश्च तपस्तीपि गङ्गानयन काम्यया। कालं महान्तं न शक्नोत् ततः कालेन संस्थितः। दिलीपस्तत्सुतस्तद्वद् अशक्तः कालमेयिवान्। भगीरथस्तस्य पुत्रस्तेऽपि सुमहत्तपः। दर्शयामास तं देवी प्रसन्ना वरदास्मि ते। इत्युक्तः स्वमभिप्रायम् सशंसावनतो नृपः। कोऽपि धारयिता वेगं पतन्त्यामे महीतले। अन्यथा भूतलं भित्त्वा नृपयास्ये रसातलम्। किं चाहं न भुवं यास्ये नरामय्यां व्रजन्त्यघम्। मृजामि तदघं कुत्र राजंस्तत्र विचिन्त्यताम्। भगीरथोवाच। साधवो न्यासिनः शान्ता ब्रह्मिष्ठा लोके पाविनाः। हरन्त्यघं तेऽङ्गसङ्गात् ते स्वास्ते यज्ञविद्धरिः। धारिष्यति ते वेगं रुद्रस्त्वात्मा शरीरिणा। यस्मिन्नोतिमिदं प्रोतं विश्वं साटीव तन्तुषु। इत्युक्त्वा स नृपो देवं तपसातोऽस्य यच्छिवम्। कालेनाल्पीयसा राजंस्तस्येषः समतुष्यत। तथेति राज्ञाभिहितं सर्वे लोकहितः शिवः। दधारावहितो गङ्गां पादपूतजलं हरेः। भगीरथः स राजर्षिर्निन्ये भुवन पावनी। यत्र स्वपितॄणां देहा भस्मीभूता श्मशेरते। रथेन वायुवेगेन प्रयान्तमनुधावति। देशान् पुनन्ति निर्दग्धान् आसिञ्चत् सागरात्मजान्। यज्जलस्पर्शमात्रेण ब्रह्मदण्डा हता अपि। सागरात्मजा दिवं जग्मुः केवलं देहे भस्मभिः। भस्मीभूताङ्गसङ्गेन स्वर्याताः सागरात्मजाः। किं पुनः श्रद्धया देवीं ये सेवन्ते धृतव्रताः। न ह्येतत्परमाश्चर्यं स्वर्ध्वन्या यदि होदितम्। अनन्तचरणाम्भोज प्रसूताय भवच्छिदः। सन्निवेश्य मनो यस्मिन् श्रद्धया मुनयो मलाः। त्रैगुण्यं दुस्त्यजं हित्वा सद्यो यातास्तदात्मतां। श्रुतो भगीरथाज्जज्ञे तस्य नाभूपरोऽभवत्। सिन्धुद्वीपस्ततस्तस्मात् दयुतायुस्ततोऽभवत्। ऋतुपर्णो नलसखो यो स्वविद्यामया नलात्। तत्त्वाच्च हृदयं चास्मै सर्वकामस्तु तत्सुतः। ततः सुदासस्तत्पुत्रो मदयन्ती पतिं नृप। आहुर्मित्रसहम्यं वै कल्मासाङ्घ्रिमुत्क्वचित्। वसिष्ठशापाद्रक्षोऽभूत् अनपत्यः स्वकर्मणा। राजोवाच। किं निमित्तो गुरोः शापः सौदासस्य महात्मनः। एतद्वेदितुमिच्छामः कथ्यतां नरहो यदि। श्रीशुक उवाच। सौदासो मृगयां किञ्चित् चरन् रक्षो जघानः। ममोच भ्रातरंसोऽथ गतः प्रतिचिकीर्षया। सचिन्तयन्नघं राज्ञः सूदिरूपधरो गृहे। गुरवे भोक्तुं कामाय पक्त्वा निन्ये नरामिषं। परिवेक्ष्यमाणं भगवान् विलोक्या भक्ष्य मञ्जसा। राजानमशपत् क्रुद्धो रक्षो ह्येवं भविष्यसि। रक्षाकृतं तद्विदित्वा चक्रे 12 वार्षिकम्। सोऽप्यपोञ्जलिनादाय गुरुं शप्तुं समुद्यतः। वारितो मदयन्त्यापो रुषतीः पादयोजहौ। दिशः खमवनीं सर्वं पश्यञ्जीवमयं नृपः। राक्षसम्भाव्यमापन्नः पादे कल्मा सतां गतः। व्यवायिकाले ददृशे
वनौपो दम्पती द्विजौ क्षुधार्तो जग्रहे विप्रं तत्पत्न्याः कृतार्थवत् न भवान् राक्षसः साक्षात् दिक्ष्वाकुणां महारथः मदीयन्त्याः पतिर्वीर नाधर्मं कर्तुमर्हसि देहि मे पत्तिकामाया अकृतार्थं पतिं द्विजम् देहोऽयं मानुषो राजन् पुरुषस्याखिलार्थदः तस्मादस्य वधो वीर सर्वार्थवद उच्यते एष हि ब्राह्मणो विद्वांस् तपः शीली गुणान्वितः आरिराधयसुर्ब्रह्म महापुरुष संहितम् सर्वभूतात्मभावेन भूतेष्वन्तर्हितं गुणैः सोऽयं ब्रह्मर्षि वर्यस्ते राजर्षि प्रविराद्विभो कथमर्हति धर्मज्ञ वधं पितुरिवात्मजः तस्य साधोरपापस्य भ्रूणस्य ब्रह्मवादिनः कथं वधं यथा बभ्रोर्मन्यते सन्मतो भवान् यद्ययं क्रियते भक्षस् तर्हि मां खादे पूर्वतः न जीवस्य विनायेन क्षणं च मृतकं यथा एवं करुणभाषिण्या विल्पन्त्या अनाथिवत् व्याघ्रः पशुमिवाखादत् सौदासः शापे मोहितः ब्राह्मणी वीक्ष्य दिदृशुं पुरुषादेन भक्षितं शोचन्त्यात्मानमुर्वीशम् अशपत् कुपिता सती यस्मान्मे भक्षितः पाप कामार्तायाः पतिस्त्वया तवापि मृत्योराधानात् अकृत् प्रज्ञादर्शितः एवं मित्रसहं शक्त्वा पतिलोकोपरायणा तदस्थिनि समिद्धेऽग्नौ प्रास्य भर्तुर्गतिं गता विशापो द्वादशाब्दान्ते मैथुनाय समुद्यतः विज्ञाय ब्राह्मणी शापम् महिष्या सनिवारितः तत् ऊर्ध्वं स तत्याज स्त्रीसुखं कर्मणा प्रजाः वसिष्ठस्तदनुज्ञातो मदयन्त्यां प्रजामधात् सा वै सप्तसमा गर्भ बिभ्रन्न व्यजायत जग्ने स्म नोदरं तस्याः सोऽस्मकस्तेन कथ्यते अस्मकान्मूलिको जज्ञे यस्त्रीभिः परिरक्षितः नारी कवचे इत्युक्तो निःछत्रे मूलको भवत् ततो दशरथस्तस्मात् पुत्रो ऐडविडस्ततः राजा विश्वसहो यस्य खट्वाङ्गश्चक्रवर्त्यभूत् यो देवैरर्थितो दैत्यान् अभिधीद्युधि दुर्जयः मुहूर्तिमायुर्ज्ञात्वैत्य स्वपुरं सन्दधे मनः न मे ब्रह्मकुलात् प्राणाः कुलदैवान्न चात्मजाः न श्रियो न मही राज्यं न दाराश्चाति वल्लभाः न बाल्येऽपि मतिर्मह्यमधर्मे रमते क्वचित् न पश्यमुत्तमश्लोकात् अन्यत् किञ्चन वस्त्वहम् देवैः काम्बरो दत्तो मह्यं त्रिभुवनेश्वरैः न व्रीडेतमहं कामम् भूतिभावनः ये विक्षिप्तेन्द्रियधियो देवास्ते स्वहृदि स्थितम् न विन्दन्ति प्रियं सस्व तात्मानं किमुतापरे अथेषु माया रजतेषु सङ्गं गुणेषु गन्धर्वपुरोपमेषु रूढं प्रकृत्यात्मनि विश्वकर्तुर्भावेन हित्वा तमहं प्रपद्ये इति व्यवसितो बुद्ध्या नारायण गृहीतया हित्वान्यभावमज्ञानं ततः स्वं भावमाश्रितः यत्तद् ब्रह्म परं सूक्ष्मम् अशून्यं शून्यकल्पितम् भगवान् वासुदेवेति यं गृह्णन्ति हि सात्विकाः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सूर्यवंशानुवर्णने नवमोऽध्यायः। श्रीकृष्णार्पणमस्तु।